ं श्रीसुदर्शनाष्टोत्तरशतनामावली ॐ सुदर्शनाय नमः ॐ हेतिराजाय नमः ॐ चक्रराजाय नमः ॐ त्रिलोचनाय नमः ॐ षट्कोणान्तरसंवर्तिने नमः ॐ सहस्राराय नमः ॐ हरिप्रियाय नमः वों कालनेमिहराय नमः ॐ बाणदैत्यराजकरान्तकाय नमः ॐ श्रुतिस्मृतिमयाय नमः ॐ भक्तपालकाय नमः ॐ देववन्दिताय नमः ॐ मधुग्ने नमः ॐ करुणावासाय नमः ॐ जगन्नादाय नमः ॐ महाज्युतये नमः ॐ जगन्मयाय नमः ॐ करालास्याय नमः ॐ रक्तमाल्याम्बरप्रियाय नमः ॐ कालानलज्युतये नमः ॐ देवाय नमः ॐ ज्वालाकेशुभाकृतये नमः ॐ दिव्यायुदेश्वराय नमः ॐ सर्वायुदेशाय नमः ॐ अरिदिवाकराय नमः वों बुज्यत् षोडशदोद्दण्डाय नमः वं किङ्किनीदामभूषिताय नमः ॐ दिव्याभरणसम्पन्नाय नमः ॐ सहस्रकिरणोज्वलाय नमः ॐ अम्बरीषस्तुतिप्रीताय नमः ॐ दुर्वासमुनिदीतिदाय नमः ॐ महाकरालदंष्ट्राज्याय नमः ॐ वारिजासनवन्दिताय नमः ॐ हृषिकेशाय नमः ॐ निर्विकल्पाय नमः ॐ दुष्टजन्तुभयङ्कराय नमः ं रणश्लाघिने नमः वों शरण्यात्मने नमः वों तिरोहितदिनेश्वराय नमः वं पौण्ड्रकाख्यशिरोहत्रे नमः वं शिशुपालशिरोहराय नमः ओं गजेन्द्रक्लेशसंहत्रे नमः वं प्रणतात्तिविनाशनाय नमः ं सहस्रारप्रतीकाशाय नमः ॐ सहस्रवदनाय नमः ॐ प्रभवे नमः ॐ अनन्ताय नमः ॐ अनन्तभूषाज्याय नमः ॐ सर्वपापप्रणाशनाय नमः ॐ षडक्षरमहामन्त्रसन्नुताय नमः ॐ शत्रुसूदनाय नमः ॐ व्योमकेशाय नमः ॐ वों भैरवाय नमः ॐ अनिदेशाय नमः ॐ प्रसन्नास्याय नमः वों महाफट्कारसन्नुताय नमः ॐ महिर्बुज्ञस्तुताय नमः ं भीमाय नमः वं भैरवाय नमः वो चण्डविक्रमाय नमः ओं पिङ्गकेशाय नमः वं अष्टबाहवे नमः वो विभवे नमः वो मर्केन्दुलोचनाय नमः वो वेदस्तुताय नमः ओं महादीपाय नमः वों चक्रिणे नमः वों रुद्रवरप्रदाय नमः वों सर्वविद्यानिधये नमः वों श्रीमते नमः वों सर्वाचागीश्वरेश्वराय नमः वं मेघगम्भीरनिनदाय नमः वों षोडशायुधमण्डिताय नमः वों सर्वभूभारसंहत्रे नमः हरये नमः वों वज्रनकान्विताय नमः वों महासूराय नमः वों भक्तलोककामदाय नमः वं प्रीतिवर्धनाय नमः वों घण्टारवाय नमः वों महावेगाय नमः वो प्रचण्डाय नमः वो विश्वतोमुखाय नमः ं ज्वालासहस्रसंविताय नमः ॐ त्रिमनये नमः ओं मुनिपूजिताय नमः ॐ महाप्रतिभटश्रेणिभीषणाय नमः ॐ गुणभूषणाय नमः वो जन्ममृत्युजरापज्ञाय नमः ॐ जगतिस्थानकारणाय नमः ं सर्वदुष्कर्मशमनाय नमः वं सद्धर्मपदचारणाय नमः वं देवताभावर्विच्छेदिने नमः वो जगन्मण्डलमण्डनाय नमः वं विद्वत्पक्षपरित्रात्रे नमः वं श्रीविष्णुकरभूषणाय नमः ओं श्रीमज्जयप्रदाय नमः ओं प्रीतिसद्गुणाय नमः वों प्रीतिषड्गुणाय नमः वं अशेषवेदनिर्व्यूढवैभवाय नमः ॐ परवैभवाय नमः वं महापृदुतरज्ज्वालापञ्जराय नमः ॐ पीतविग्रहाय नमः ॐ महाप्रहरणग्रामण्डिताय नमः ॐ भुवनेश्वराय नमः ॐ श्रीमते नमः वों तेजो स्वादुतेजोमूर्तये नमः ॐ त्रयीमयाय नमः